श्रीललितासहस्रनामस्तोत्रं माला। वाशिन्यादि वाग्देवता ऋषयः। अनुष्टुप् छन्द। श्रीललिता परमेश्वरी देवता। श्रीमद्वाग्भवकुटेति बीजं। मध्यकुटेति शक्तिः। शक्तिकुटेति कीलकं। श्रीललिता महात्रिपुरसुन्दरी प्रसादसिद्धिद्वारा चिन्तितफलावाप्त्यर्थे जपे विनियोग ध्यानम्। सिन्दूरारुणविग्रहं त्रिनयना माणिक्यमौली स्फूर्त तारानायकशेखरा स्मितमुखी मापिना वक्षरुहामा पाणिभ्यामालिपूर्णा रत्नचषकं रक्तोपलं बिभ्रतिं शौभ्यं रत्नघटस्थः रक्तचरणां ध्यायेत पराम्बिकाम् अरुणां करुणां तरङ्गिताक्षि धृतापशाङ्कुशपुष्पबाणचापाम् अमेदामिं भीरावृतां मयूखैरहमित्येव विभावये भवानीं ध्यायेत पद्मासनास्थां विकसितवदनां पद्मत्रयात्ताक्षिं हेमाम्भा पीतवस्त्रां करकलिता सद्धेम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततम् अभयदां भक्तनम्रा भवानीं श्रीविद्यां शान्तमूर्तिं सकलासुरनुतां सर्वसमत्प्रदात्रीं शुकुङ्कुं विलेपनामम्लिकुञ्चुम्बी कस्तूरिकां समन्दहसितेक्षणां सहक्षरचापापाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्याभूषाम्बरां जपाकुसुं भासुरां जपविधौ स्मरेद्। दाम्बिकाः श्रीललिता सहस्रनामस्तोत्रम्। ॐ श्रीमाता श्रीमहाराज्ञी श्रीमता सिंहासनेश्वरी चिदाग्निकुण्डसम्भूता देवकार्यसमुद्यत्या उद्यभानु सहस्रभ चतुर्बाहु समन्विता रागस्वरूपा पाषाढ्यः क्रोधाराङ्कुशोज्ज्वला मनोरूपेक्षो कोदण्डा पञ्चतन्मात्रसायकाः निजारुणा प्रभापूर मज्जब्रह्माण्डमण्डला चम्पकाशोकपुन्नागः सौगन्धिकलसत्कच कुरविन्दमणिश्रेणीकनत्कोटीरमण्डिताः। अष्टमी चन्द्रविभ्राजः दलिका अस्थलाः शोभिताः मुखचन्द्रः कलङ्काभा मृगनाभि विशेषका वदनस्मरा माङ्गल्याग्रहतोरणचिङ्किलाः वक्त्रलक्ष्मीपरिवाह चलमिन्नाभलोचनाः नवचम्पका पुष्पाभः नाशादण्डविराजिता ताराकान्तितिस्कारी नाशाभरणाभासुराः कदं मञ्जरी कृप्ता कर्णपूरमनोहरा ताङ्कयुगलिभूता तपनोङ्को मण्डलाः पद्मरागशिलादर्श परिभावी कपोलभूः नवविद्रुं बिम्बक्ष्रीनय्यङ्कारी रदङ्क्षक्तरा शुद्धविद्याङ्कुराकुरा द्विजा पङ्क्ति द्वैज्वालः कर्पूरविटिकामोदक समार्कर्षि दिगन्तरा। निजसल्लापमार्यूध निर्भीभत्सीरकच्छपि मन्दस्मितप्रभापुरा मञ्जत्कामेश मानसाः कलानाकीलशादृश्य चिबुक्ष्री विराजिता कामेशबद्धमाङ्गल्य सूत्राशोभितकन्धरा कनकान्द केयूरा कमनीया भुजान्विता रत्नग्रैवेयचिन्ताकः लोलमुक्ताः फलान्विता कामेश्वर प्रेमरत्न मणिप्रतीपणस्तनि नाभ्यालवाय रोमाली लताफला कुचद्वयी लक्षरोमा लताधारता समुन्नय मध्यमाः स्तनभारदलन्मध्य पटन्मध्य बलित्रया। अरुणारुणा कौसुम्भः वस्त्रभास्वतकटितटि रत्नकिङ्किणा रम्यः रसनादामाभूषिताः कामेशज्ञातसौभाग्यः मार्दवोरु त्वय्यान्ति वा माणिक्य मुकुटाकारः जानुद्वय विराजिता। इन्द्रगोप परिक्षप्त स्मरणतुणाभाः जङ्घिका गूढगुल्फा कर्मपुष्ट जयिष्णु प्रपदान्विता नखदिधीतिः सञ्छन्नः नमज्जन्नः तमोगुणा पट्टद्वय प्रभाजालः पराकृत सरोरुहा सिञ्जानः मणिमञ्जिरमण्डित श्रीपदाम्बुजा मराली मन्दगमना महावालण्यशेवधि सर्वारुणा नवद्याङ्गी सर्वाभरणभूषिताः शिवकामेश्वर कस्या शिव स्वाधीनवल्लभाः। सुमेरुमध्यसङ्ग्रस्थः श्रीमन्नगरनायिकाः चिन्तामणिः ग्रन्थास्थः पञ्च ब्रह्मासनसंस्थिता। महापट्टाटवीसंस्था कदम्बः वनवासिनीः सुधासागरमध्यस्थः कामाक्षी कामदायिनी देवर्षिगणसङ्घातः अस्तु मानात्तव वैभवाः। भण्डारासुतवधो युक्तः शक्तिसेना समन्विता सम्पत्करी समारूढ सिन्धूरवज्रसेविताः अश्वारूढाधिष्ठि ताश्वकोटिकोटिभिरावृता। चक्रराजरथारूढ सर्वायुधपरिष्कृता गेयचक्ररथारूढ मन्त्रिणी परिसेविताः गिरिचक्ररथारूढः दण्डनाथा परस्कृता ज्वालामालिनी काक्षित् वहिनी प्राकारमध्यगा भण्डै सैन्यावधो युक्तः शक्तिविक्रमहर्षिता नित्या पराक्रमाटोपः निरीक्षण समुत्सुका भण्डपुत्रवधो युक्तः बालविक्रमनन्दिताः मन्त्र्यम्बा विरचिता विशङ्गवधतोषिताः विशुक्रः प्राणहरणः वाराहि वीर्यनन्दिता कामेश्वरमुखालोकः कल्पिता श्रीगणेश्वरा। महागणेश निर्भन्ना विघ्नयन्त्रः प्रहर्षिताः। भण्डासुरेन्द्रनिर्मुक्तः शस्त्रप्रयस्त्रवर्षिणी कराङ्गुलीनखोत्पन्नः नारायण दशाकृति महापाशुपतास्त्राङ्गी निर्दिग्धासुरसैनिका कामेश्वरास्त्रनिर्दग्ध सभण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्राद्रि देवसंस्तुता वैभवा हरनेत्राग्निसन्दिग्ध कामसञ्जीवन्नौषधि श्रीमद्वाग्भवकूटैका स्वरूपमुखपङ्कजा कण्ठाधकटिपर्यन्त मध्यकुटस्वरूपिणी शक्तिकुटैतापन कट्ययोभागधारिणी। मूलमन्त्रात्मिका मूलकूटत्रकलेबरा कलामृतैका रसिकाः कूलसङ्केतपालिनी कलाङ्गना कुलान्तस्था कौलिनी कुलयोगी कुला आसामान्यात्तस्था समयाचारा तत्परा मूलाधारै निलया ब्रह्मग्रन्थिविभेदिनी मणिपुरान्तरुदिता विष्णुग्रन्थिविधेविनी आज्ञाचक्रान्तलास्था रुद्रग्रन्थिविभेदिनी सहस्राम्बुजारूढसुधा साराभिवर्षिणी तड्डिल्लता समारुचि षट्चक्रोपरि संस्थिता महाशक्ति कुण्डलिनी विसन्तन्तु तनीयशी भवानी भवानागम्या भवारण्यकुठारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भव शारराध्या शर्वाणी शर्मदायिनी शाङ्करी श्रीकरी साद्धवी शञ्चन्द्रानिभानना शातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्फला शान्ता निष्कामा निरुपल्लवा नित्यमुक्ता निर्विकरा निरपञ्चा निराक्षया नित्यशुद्ध्या नित्यबुद्ध्या निरवध्या निरन्तरा निष्कारणा निष्कलङ्का निरुपाधिरनिश्वरा निरागारागमथनी निर्मदा मदनाशिनी निश्चिन्तता निहङ्कारा निर्मोहा मोहनाशिनी निर्ममा महातान्हन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निशंसया संययग्नि निर्भवां भवामाशिनी निर्विकल्पा निराबाधा निर्भेदभेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा निस्तुला नीलचीकुरा निरपाया निरत्तया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा दुष्टदुरा दुराचारा शमनी दोषवर्जिता सर्वज्ञा सान्द्रकरुणा समानाधीव वर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गति सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा माहेश्वरी महादेवी महालक्ष्मीरमृट्प्रिया महारूपा महापूजा महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारती। महाभोगा महैश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगी योगेश्वरी। महातन्त्रा महामन्त्रा महायन्त्र महासना महायागक्रमाराध्या महाभैरवा पूजिता महेश्वरा महाकल्प महाताण्डव साक्षिणी महाकामेश महिषी महात्रिपुरा सुन्दरी चतुष्ठा चुपायाराढ्ये चतुष्ठी कलामयी महाचतुष्ठिकोटीये योगिनी गणसेविता मनुविद्या चन्द्रविद्या चन्द्रमण्डला मध्यगा चारुरूपा चारुहासा चारुचन्द्रकलाधरा चराचर जगन्नाथ चक्रराजनिकेतना पार्वती पद्मये नयना पद्मराग समप्रभा पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी चिन्मयी परमानन्द विज्ञानघनरूपिणी ध्याये ध्यातृध्यायरूपा धर्माधर्मविवर्जिता विश्वरूपा जागरिणी सपन्ती तैजसात्मिका सुप्ता प्रजात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। संहारिणी रुद्ररूपा तिरोधान करीश्वरी सदाशिवानुहग्रदया पञ्चकृत्यपरायणा भानुमण्डला मध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभ सहोदरी। उन्मेष निमिषोत्पन्न विपन्न भुवनावली सहस्रशीर्षवदनाः सहस्राक्षी सहस्रात अप्रब्रह्म कीटजननी वर्णाश्रमा विधायिनी निजाज्ञारूपनिगमाः पुण्यारूपफलप्रदा श्रुतिसीमन्तसिन्दूरी कृतापादाज्वधूलिका सकलागमाः सन्दोह शुक्लीसम्पुटमौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिकानादिनिधनाः हरिब्रह्मेन्द्रसेविता नारायणी नादरूपा नामरूपा विवर्जिता हिंकारी हिर्मती हृदया हे पपादेयवर्जिता राजराजाचिरार्ताग्री रम्या राजीवलोचना रञ्जनी रमणिरस्यास रणत्किङ्किणी मेखला रमा राकेन्दुवन्दना रतिरूपा रतिप्रिया रक्षाकरी रासक्ष्मी रामा रमणलम्पटा काम्या कमला कमलारूपा कदम्बः कुसुमप्रिया कल्याणी जगती कन्दा करुणारससागरा कलावती कलालापा कान्ता कादम्बरीप्रिया वरदा वामनया वारुणी मदा विह्वला विह्वला विश्वाधिका विद्विद्या विन्ध्याचल निवासिनी त्रिधात्री वेदजननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धिविनिर्मुक्ता क्षेत्रपाल समर्चिता विजय विमलवन्द्या वन्दारुजनवत्सला वाग्वादिनी वामकेशिः भग्निमण्डलवासिनी भक्तिमता कल्पतिका पशुपाशविमोचिनी संहृताशेषपषण्डा सदाचारी प्रवर्तिका। तापत्र्याग्निसन्तप्तः समाह्रलादनचन्द्रिका तरुणी तापसाराध्यः तनुमध्यातमोपः चितिस्तपदः लक्ष्यार्था चितेकरसरूपिणी स्वात्मानन्दलवीभूत ब्रह्माद्यानन्दः सन्तति पराप्रत्यक्चितिरूपा पश्यन्ती परदेवता मध्यमा वैखरीरूपा भक्तमानसहंसिका कामेश्वरा प्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता ओढ्याणपीठनीलया बिन्दुमण्डलवासिनी रहोयागक्रमाराध्या रहस्तः पर्णतर्पिता सद्यप्रदादिविश्वाः साक्षिणी सक्षिवर्जिता षडङ्गवदेवतायुक्तषाडगूय परिपूरिता नित्यक्लिन्ना निरूपमा निर्वाणसुखदायिनी नित्या षोडिकरूपा श्रीकण्ठार्धशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ताव्यक्ता स्वरूपिणी व्यापिनी विविधाकारः विद्याविद्यास्वरूपिणी महाकामेशनयनः कुमुदाहालादकौमुदी भक्तहार्दतमोभेद भानुमद्दानुसन्तति शिवदूती शिवाराध्यः शिवमृति शिवङ्करी शिवप्रिया शिवपरा शिष्टिष्टा शिष्टपूजिता अप्रेमः अप्रमेया स्वप्रकाशा मनोवाच मनोगोचरा चिच्छत्तिष्ठा चेतनारूपा जड्या शक्तिरजडात्मिका गायत्री व्याहृतसन्ध्या द्विजवृन्दानिषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निसीमा महिमा नित्यं यौवनामदशालिनी मदघृणिता रक्ताशी मदपाटला गण्डभू चन्द्रदर्वा दीर्घाङ्गी चाम्पेया कुसुमप्रिया कुशला कोमलाकार कुरुकुल्लाकुलेश्वरी कुलकुण्डालय कौलमार्ग तत्पराः सेविता कुमारगणनाथाम्बा तुष्टिपुष्टिमतिर्धृति शान्ति स्वस्तिमती कान्तिर नन्दिविघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचला वासिनी सुमुखी नलिनी शुभ्रः शोभना सुरनायिकी कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिताः सिद्धेश्वरी सिद्ध्यविद्या सिद्धमाता यशस्विनी विशुद्धिचक्रनीलया रक्तवर्णा त्रिलोचनाः खट्वाङ्गवादिप्रहरणा वदनैका समन्विता पायसन्ना प्रियत्कस्था पशुलोकभयङ्करी अमृतादिमहाशक्ति संवृता डाकिनीश्वरी अनाहताब्जनिलयाः श्यामाभावदन्वद्या दंष्ट्रज्वालाक्षमालादि धरारुधिस्थिता कालरात्रादिशक्तौ ह्यः भृता सन्निग्धन्प्रिया महावीरेन्द्रवरदाः राकिण्यम्बस्वरूपिणी महिपुराब्जनीलयाः। वदन्त्रया संयुता वर्जादिकायुधोपेताः डामर्यादिभिरावृता रक्तवर्णामासनिष्ठा गुडान्नाः प्रीतमानसा समस्तभक्तसुखदाः लाकिन्यम्बा स्वरूपिणी स्वाधिष्ठानाष्टनाम्बुजः गता चतुर्वक्तमनोहरा शूलाद्यायुधसम्पन्ना पीतवर्णातिगर्विता मदोनिष्ठा मधुप्रीता बन्धिन्यादिसमन्विता दयन्नासक्तहृदयाः काकिनीरूपधारिणी। उमा शैलेन्द्रतनया गौरी गन्धर्वः सेविताः विश्वगर्भा स्वर्णगर्भवरदा वागधीश्वरी। धन्या गम्या परिच्छेदया ज्ञानदा ज्ञानविग्रहा सर्ववेदान्तसंवेदया सत्यानन्दस्वरूपिणी लोपामुद्राचिता लीला कप्ता ब्रह्माण्डमण्डला अदृश्यादृश्यरहिताः विज्ञात्री वेदवर्जिता योगिनी योगदा योग्ययोगानन्दा युगन्धरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सत्तसवृत्तपारिणी अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्दैवैताद्वैवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्रह्मणामणि ब्राह्मणी ब्रह्मनन्दा बलिप्रिया भाषारूपा बृहत्सेना भावा भावा विवर्जिता सुखाराध्या शुभकरी शोभना शुलभागति राजराजेश्वरी राज्य राज्यदायिनी राज्यवल्लभा राजत्कृपा राजपीठ निवेशित निजाश्रिता राज्यलक्ष्मी कोशनाथ चतुरंगा बलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागरमेखला प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी विशृङ्खला विभक्तस्थाः वीरमाता विप्रतपृषु मुकुन्दा मुक्तिनीलयाः मूलविग्रहरूपिणी भावज्ञा भवरोगघ्नी भवचक्रप्रवर्तिनी छन्दसारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिर उमा वैभवाहं वर्णरूपिणीं जन्ममृत्युं जरा तत्पजनवृशान्तिदायिनीं सर्वोपनिषदुद्धाघुष्टा शान्तयति कलात्मिका गम्भीरा गगनास्थस्था गर्विता ज्ञानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्थविग्रहा कार्यकारणा विमूर्तक्ता कामकेली तरङ्गिता कनत्कनत्कता टङ्कलीला विग्रहं धारिणीम् अजाक्षया विनिर्मुक्ता मुग्धा प्रिया प्रसादिनी अन्तर्मुखा समाराध्य बहिर्मुखा सुदुर्लभां यत्रित्यत्रि त्रयीति वग्रनीलयाः त्रिस्था त्रिपुरमालिनीः निरामया निराम्बलाः स्वरात्मरामसुधाश्रुति संसारपङ्कनिर्मग्नः समुद्ररणपण्डितः यज्ञप्रिया यज्ञत्रिः यजमानस्वरूपिणी धर्मधारा धनायक्षा धनधान्या विवर्धिनी। विप्रप्रिया प्रियारूपाः विश्वभ्रमणाकारिणीम्। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृति ओजवती द्वतीधरा यज्ञरूपा प्रियव्रता दुराराध्या दुराधर्षा पाटली कुसुमप्रिया महती मेरुनीलया मन्दारः कुसुमप्रिया वीराराध्या वीराङ्पा विरज्जा विश्वतोमुखीम्। प्रत्यग्रूपा पराकाशः प्राणदा प्राणस्वरूपिणी मार्तण्डभैरवाराध्य मन्त्रिणी यस्थराज्ययु त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापराम्। सत्यज्ञानानन्दरूपा सामरस्या परायणा कपर्दिनी कलामाला कामधूक कामरूपिणी कलानिधि काव्यकला रसज्ञा रसाशेवधि पुष्टा पुरातना पूज्या पुष्करा पुष्करीक्षणा परञ्ज्योति परं धामं परमाणु परात्परा पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तयार्मिनी सती ब्रह्माणी ब्रह्मजननी बहुरूपा बुधार्जिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृति। विश्वग्रासा विद्रुमाभा वैष्णवी विश्वरूपिणी अयोनिरायोनिनीलया कूटस्था कुलरूपिणी वीरयोगिष्ठिप्रिया वीरा नैष्कर्म्यानादरूपिणी विज्ञानकलनाकल्या विदग्धा बन्धवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदाशिव कुटुम्बिनी सव्यापसव्यमार्गरस्था सर्वापदा विनिवारिणी स्वस्था स्वभावमधुरा धीरधीरसमर्चितं चैतन्यार्धसमाराध्य चैतन्यकुसुमप्रिया सदोदिदा सदा तुष्टा तरुणादित्यपाटलाहं दक्षिणा दक्षिणाराध्यदस्मेरः मुखाम्बुजा कौलिनी केवनार्घय केवल्यापददायिनीम्। अस्तोत्रप्रिय अस्तुतिमति श्रुतिसंस्तुता वैभवः मनस्विनी मानवती महेशो मङ्गलाकृति विश्वमाता जगत्तात्री विशालाक्षी विरागिणी प्रगल्लभा परमोदारा परामोदा मनोमयी यं कोशी विमानस्थ वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्च प्रेतमञ्चाधिशायिनी पञ्चमयी पञ्चभूतेषि पञ्चसङ्ख्योपचारिणी शाश्वती शाश्वत्यर्वा शर्मदा शम्भुमोहिना। धराधरसुता धन्या धर्मिणि धर्मवर्धिनि लोकातीता गुणातीता सर्वातीता शमात्मिका बन्धुका कुसुमप्रख्या बाला लीला विनोदिनी सुमङ्गली सुखकरी सुवेशाढ्या सुवासिनी सुवासिन्यर्चनप्रीता शोभना शुद्धमानसाम् बिन्दुतर्पणा सन्तुष्टाः पूर्वजाः त्रिपुराम्बिकाः। दशमुद्रा समाराध्या त्रिपुराश्री वशङ्करी। ज्ञानमुद्रा ज्ञानगम्या ज्ञानगेयस्वरूपिणी। योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा। अनघा दुग्धोच्चारित्रा वाञ्छितार्यप्रदायिनी। अभ्यासातिशयज्ञता षडध्वातिरूपिणी। अव्याजकरुणामूर्ति अज्ञानध्यान्तदीपिका। आबालगोपी विदिता सर्वानुङ्खल्यशासना। श्रीचक्रराजनीलया श्रीमत्त्रिपुरसुन्दरी। श्रीशिवा शिवशक्तयरूपिणी ललिताम्बिका एव श्रीललिता देव्या नाम्ना सहस्रं कं जगुम्। इति श्री ब्रह्माण्डपुराणे उत्तरे खण्ड श्रीहयग्रीवागस्त्यसंवादे श्रीललिता सहस्रनामम् अस्तोत्र कथनं सम्पूर्णम्।